कन्यादाने महादानं सर्वदानेषु दुर्लभं तदव्यदेवयोगेन त्वामि गृहाणि वरोतिनं विवाहकन्या प्रदास्यहं पितृदातारिणाय च। मङ्गलं पुण्डरीकाक्षा मङ्गलाय तनोहरि मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वजा मङ्गलं पुण्डरीकाक्षा मङ्गलाय तनोहरि भूमिमङ्गलं भूमिमङ्गलं उदकमङ्गलं उदकमङ्गलं अग्निमङ्गलं अग्निमङ्गलं वायुमङ्गलं वायुमङ्गलं गगनमङ्गलं गगनमङ्गलं सूर्यमङ्गलं सूर्यमङ्गलं चन्द्रमङ्गलं चन्द्रमङ्गलं जगन्मङ्गलं जगन्मङ्गलं जीवमङ्गलं जीवमङ्गलं देहमङ्गलं देहमङ्गलं मनोमङ्गलं मनोमङ्गलं आत्ममङ्गलं आत्ममङ्गलं भवतु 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 भवतु। सिन्दूरे सर्वसौभाग्यं सिन्दूरे सुखसम्पदा नमामि चैव श्रीमन्ते सिन्दूरे सुखवर्धनं सिन्दूरे सर्वसौभाग्यं